षडाननं चन्दनलेपिताङ्गं महोरसं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये। जाज्वल्यमानं सुरवृन्दवन्ध्यं कुमारधारा तटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये। द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसिन्ददानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये। सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रथमीशपुत्रम् इष्टान्नदं भूसुरकामधेनं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। यः श्लोकपञ्चमिदं पठतीह भक्त्या ब्रह्मण्यदेवा विनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यदिष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव।